नाथो लोकानाथो नीलाद्रिसपरो हरिः दीनबन्धुर्दय सिन्धुः कृपालुः जनरक्षकः कम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगदम्बलको व्यापी सर्वव्यापी सुरेश्वरः लोकाराजो देवराजः सकारो भूपश्च भूपतिः नीलाद्रिपतिनाथश्च अनन्तः पुरुषोत्तमः अक्षयोऽध्याय कल्पतरुविमलप्रतिवर्धनः वरदसध्वजः बलभद्रो वासुदेवो माधवो मधुसूदनः दैत्यारिः पुण्डरीकाक्षो वनमालिबालाप्रियः ब्रह्मा विष्णुः वृष्णिवंशो मुरारी कृष्णकेशवः श्रीराम सच्चिदानन्दो गोविन्द परमेश्वरः विष्णुर्जिष्णुर्महाविष्णु प्रभविष्णुर्महेश्वरः लोककर्ता जगन्नाथो महाकर्ता महेश महर्षि कपिलाकार्यो लोकाचारी सुरो हरिः आत्मा च जीवपालश्च सूरः संसारपालकः एको नैको मम प्रियो ब्रह्मवादी महेश्वरः वरः सर्वप्रियो रामप्रियो द्विभुजाश्च चतुर्बाहुः सताबाहुः सहस्रकः पद्मपत्रविसलक्षः पद्मगर्भः परो हरिः पद्महस्तो देवपालो दैत्यारिर्दैत्यनाशनः कैटुरमूर्तिसकैटरबहुस्कटुरानसेवितः पद्महस्तास्कक्रपाणिः शङ्खहस्तो गदाधरः महावैकुण्ठवसि च लक्ष्मी प्रतिकारः सदा विश्वनाथ प्रीतिदश्च सर्वदेवप्रियङ्करः विश्वव्यापी दारुरूपस्कन्दसूर्यविलोचनः वरप्रियव्यापी गुप्तगङ्गगोपालब्धिश्च तुलसी प्रतिवर्धनः जगदीशः श्रीनिवासः श्रीपतिः श्रीगदाग्रहः सरस्वती मूलाधारः श्रीतत्सः श्रीदयानिधिः प्रजापतिः भृगुपतिर्भर्गवो नीलसुन्दरः योगमाया गुणरूपो जगद्योनिस्वरो हरिः आदित्यः प्रलयोद्धरि अदो संसारपालकः एपाविस्ता पद्मपाणिर्मूर्तिजगदाश्रयः पद्मनाभो निराकारः निर्लिप्तः पुरुषोत्तमः कृपाकरः जगद्व्यापी श्रीधरः शङ्खशोभितः समुद्रकोटिगम्भीरो देवता प्रतितः सदा सुरापतिर्भूतपतिर्ब्रह्माचारी पुरन्दरः आकाशवायुमूर्तिश्च ब्रह्ममूर्तिर्जले स्थितः ब्रह्मा विष्णुर्दस्तिफला परमोऽमृतदाय परमानन्दसम्पूर्ण पुण्यदेहपरायण योगमाया गुणरूपो जगद्योनिस्वरो हरिः आदित्यः प्रलयोद्धरि अगौ संसारपालकः वर्तपाविष्ट्रा पद्मपाणिर्मूर्तिजगदाश्रयः पद्मनाभो निवाकापत्तिर्नुकृद्धुचोर्दः कृपाबरः जगद्व्यापी श्रीतिश्च गोपतिरमरुतं पतिः मनोबुद्धिरहमकारकमादिक्रोधनाशनः वरक्रोधसतनः कामदे कामपाल कामलभवा शत्रुनाशि कृपासिन्धुः कृपालु परमेश्वरः देतत्रता देवमाता भ्राता बन्धुपिता सखा बलवृद्धस्तनुरूपो विश्वकर्मा बलो बलः वरबलो बबला अनेतमूरुनि सततमु सत्तावादी सा कुन्नतिः योकब्रह्मपहर्कं हस्फूलकं हसरेश्वरः आरभ्यापे सदा जायो सरः पूर्वश्च भूपतिः परः सर्वभूरिपस्ता भूरपालक शुद्रा नामो रविसोरविमायिक
निगमनः मारः सहसाच्छन्मा कर्मः परमायतः मदारिणा कदं होमजो हारेश्वरो आग्रह सगस्मै सोर